अथ श्री पंचमुखी हनुमान स्तोत्रम्। ओम नमो हनुमते रुद्रावताराय पंचमुखाय दीप्तिमते सर्वरक्षाकराय स्वाहा शत्रुनाशकरक्षाय च नमः। पूर्वे मुखे वीर्यवान् कपिमुखः पातु मां संकटे सदा शक्तियुक्तो रक्षणार्थं हनुमान् भक्तवत्सलः। दक्षिणे नृसिंहवदनं दहतु पापं समस्तकं दुष्टदैत्यान् विनाशाय भक्तहृदयसम्पदा। पश्चिमे गरुडास्यं च विषहरं शुभदायकं भूतप्रेतविनाशाय दुःखशोकविनाशनम्। उत्तरमुखे वराहीशं पातालभयभञ्जनं भक्तानां जीवनदं सदा वरप्रदं च नाशकम्। ऊर्ध्वे हयग्रीवमुखं ज्ञानबुद्धिप्रदायकं मोहतमस्नाशकं च साधकस्य शुभप्रदम्। पंचवदनसंयुक्तं शान्तिकल्पतरुं विभुं सर्वशत्रुनिवारणं रक्षणं मे प्रदातु तत्। दृढं कवचमेतत्तु पञ्चमुखासमुद्भवं धारणं यः करोति सदा भयं तस्य न विद्यते। रक्ष रक्ष महावीरं हनुमान् मारुतात्मजा सर्वदोषविनाशाय पवनसुत नमोऽस्तु ते। रामदूतं दयासिन्धुं जगद्रक्षां करोतु मां वज्रदेहं महाबाहुं हनुमन्तं नमाम्यहं। सिंहिकाया विनाशकं सूर्यास्तम्भनकारकं लङ्काविध्वंसकं वीरं वन्दे वज्रायुधं प्रभुं। मन्त्रगोप्तं च एतत्तु रहस्यं भक्तवत्सलं न तस्य शत्रुभयं किञ्चित् न रोगभयं भवेत् तथा। दुष्टग्रहादिपीडायां सङ्कटे मारकव्यूहे एतत् कवचं पठित्वा च लभते जयमुत्तमम्। सर्वरोगप्रशमनं दुःखनाशनकारकं हनुमन्तं विस्मरेन्नित्यं सुखं सौख्यं च लभ्यते। इदं स्तोत्रं महापुण्यं पञ्चमुख्यात्मकं शुभं श्रद्धया पठते यस्तु लभते परमं पदम्। ॐ नमो हनुमते रुद्रावताराय पंचमुखाय दीप्तिमते सर्वरक्षाकराय स्वाहा शत्रुनाशकरक्षाय च नमः। पूर्वे मुखे वीर्यवान् कपिमुखः पातु मां संकटे सदा शक्तियुक्तो रक्षणार्थं हनुमान् भक्तवत्सलः। दक्षिणे नृसिंहवदनं दहतु पापं समस्तकं दुष्टदैत्यान् विनाशाय भक्तहृदयसम्पदा। पश्चिमे गरुडास्यं च विषहरं शुभदायकं भूतप्रेतविनाशाय दुःखशोकविनाशनम्। उत्तरमुखे वराहीशं पातालभयभञ्जनं भक्तानां जीवनदं सदा वरप्रदं च नाशकम्। ऊर्ध्वे हयग्रीवमुखं ज्ञानबुद्धिप्रदायकं मोहतमस्नाशकं च साधकस्य शुभप्रदम्। पंचवदनसंयुक्तं शान्तिकल्पतरुं विभुं सर्वशत्रुनिवारणं रक्षणं मे प्रदातु तत्। दृढं कवचमेतत्तु पञ्चमुखासमुद्भवं धारणं यः करोति सदा भयं तस्य न विद्यते।
रक्ष रक्ष महावीरं हनुमान्मारुतात्मजा सर्वदोषविनाशाय पवनसुत नमोऽस्तु ते रामदूतं दयासिन्धुं जगद्रक्षां करोतु मां वज्रदेहं महाबाहुं हनुमन्तं नमाम्यहं सिंहिकाया विनाशकं सूर्यास्तम्भनकारकं लङ्काविध्वंसकं वीरं वन्दे वज्रायुधं प्रभुं मन्त्रगुप्तं च एतत्तु रहस्यं भक्तवत्सलं न तस्य शत्रुभयं किञ्चित् न रोगभयं भवेत् तथा दुष्टग्रहादिपीडायां सङ्कटे मारकव्यूहे एतत् कवचं पठित्वा च लभते जयमुत्तमं सर्वरोगप्रशमनं दुःखनाशनकारकं हनुमन्तं विस्मरेन्नित्यं सुखं सौख्यं च लभ्यते इदं स्तोत्रं महापुण्यं पञ्चमुख्यात्मकं शुभं श्रद्धया पठते यस्तु लभते परमं पदम् ॐ नमो हनुमते रुद्रावताराय पञ्चमुखाय दीप्तिमते सर्वरक्षाकराय स्वाहा शत्रुनाशकरक्षाय च नमः पूर्वे मुखे वीर्यवान् कपिमुखः पातु मां सङ्कटे सदा शक्तियुक्तो रक्षणार्थं हनुमान् भक्तवत्सलः दक्षिणे नृसिंहवदनं दहतु पापं समस्तकं दुष्टदैत्यान् विनाशाय भक्तहृदयसम्पदा पश्चिमे गरुडास्यं च विषहरं शुभदायकं भूतप्रेतविनाशाय दुःखशोकविनाशनम् उत्तरमुखे वराहीशं पातालभयभञ्जनं भक्तानां जीवनदं सदा वरप्रदं च नाशकम् ऊर्ध्वे हयग्रीवमुखं ज्ञानबुद्धिप्रदायकं मोहतमस्नाशकं च साधकस्य शुभप्रदं पञ्चवदनसंयुक्तं शान्तिकल्पतरुं विभुं सर्वशत्रुनिवारणं रक्षणं मे प्रदातु तत् दृढं कवचमेतत्तु पञ्चमुखासमुद्भवं धारणं यः करोति सदा भयं तस्य न विद्यते रक्ष रक्ष महावीरं हनुमान्मारुतात्मजा सर्वदोषविनाशाय पवनसुत नमोऽस्तु ते रामदूतं दयासिन्धुं जगद्रक्षां करोतु मां वज्रदेहं महाबाहुं हनुमन्तं नमाम्यहं सिंहिकाया विनाशकं सूर्यास्तम्भनकारकं लङ्काविध्वंसकं वीरं वन्दे वज्रायुधं प्रभुं मन्त्रगुप्तं च एतत्तु रहस्यं भक्तवत्सलं न तस्य शत्रुभयं किञ्चित् न रोगभयं भवेत् तथा दुष्टग्रहादिपीडायां सङ्कटे मारकव्यूहे एतत् कवचं पठित्वा च लभते जयमुत्तमं सर्वरोगप्रशमनं दुःखनाशनकारकं हनुमन्तं विस्मरेन्नित्यं सुखं सौख्यं च लभ्यते इदं स्तोत्रं महापुण्यं पञ्चमुख्यात्मकं शुभं श्रद्धया पठते यस्तु लभते परमं पदम् ॐ नमो हनुमते रुद्रावताराय पञ्चमुखाय दीप्तिमते सर्वरक्षाकराय स्वाहा शत्रुनाशकरक्षाय च नमः पूर्वे मुखे वीर्यवान् कपिमुखः पातु मां सङ्कटे सदा
शक्तियुक्तो रक्षणार्थं हनुमान् भक्तवत्सलः दक्षिणे नृसिंहवदनं दहतु पापं समस्तकं दुष्टदैत्यान् विनाशाय भक्तहृदयसम्पदा पश्चिमे गरुडास्यं च विषहरं शुभदायकं भूतप्रेतविनाशाय दुःखशोकविनाशनम् उत्तरमुखे वराहीशं पातालभयभञ्जनं भक्तानां जीवनदं सदा वरप्रदं च नाशकम् ऊर्ध्वे हयग्रीवमुखं ज्ञानबुद्धिप्रदायकं मोहतमस्नाशकं च साधकस्य शुभप्रदं पञ्चवदनसंयुक्तं शान्तिकल्पतरुं विभुं सर्वशत्रुनिवारणं रक्षणं मे प्रदातु तत् दृढं कवचमेतत्तु पञ्चमुखासमुद्भवं धारणं यः करोति सदा भयं तस्य न विद्यते रक्ष रक्ष महावीरं हनुमान् मारुतात्मजा सर्वदोषविनाशाय पवनसुत नमोऽस्तु ते रामदूतं दयासिन्धुं जगद्रक्षां करोतु मां वज्रदेहं महाबाहुं हनुमन्तं नमाम्यहं सिंहिकाया विनाशकं सूर्यास्तम्भनकारकं लङ्काविध्वंसकं वीरं वन्दे वज्रायुधं प्रभुं मन्त्रगुप्तं च एतत्तु रहस्यं भक्तवत्सलं न तस्य शत्रुभयं किञ्चित् न रोगभयं भवेत् तथा दुष्टग्रहादिपीडायां सङ्कटे मारकव्यूहे एतत् कवचं पठित्वा च लभते जयमुत्तमं सर्वरोगप्रशमनं दुःखनाशनकारकं हनुमन्तं विस्मरेन्नित्यं सुखं सौख्यं च लभ्यते इदं स्तोत्रं महापुण्यं पञ्चमुख्यात्मकं शुभं श्रद्धया पठते यस्तु लभते परमं पदम् ॐ नमो हनुमते रुद्रावताराय पञ्चमुखाय दीप्तिमते सर्वरक्षाकराय स्वाहा शत्रुनाशकरक्षाय च नमः पूर्वे मुखे वीर्यवान् कपिमुखः पातु मां सङ्कटे सदा शक्तियुक्तो रक्षणार्थं हनुमान् भक्तवत्सलः दक्षिणे नृसिंहवदनं दहतु पापं समस्तकं दुष्टदैत्यान् विनाशाय भक्तहृदयसम्पदा पश्चिमे गरुडास्यं च विषहरं शुभदायकं भूतप्रेतविनाशाय दुःखशोकविनाशनम् उत्तरमुखे वराहीशं पातालभयभञ्जनं भक्तानां जीवनदं सदा वरप्रदं च नाशकम् ऊर्ध्वे हयग्रीवमुखं ज्ञानबुद्धिप्रदायकं मोहतमस्नाशकं च साधकस्य शुभप्रदं पञ्चवदनसंयुक्तं शान्तिकल्पतरुं विभुं सर्वशत्रुनिवारणं रक्षणं मे प्रदातु तत् दृढं कवचमेतत्तु पञ्चमुखासमुद्भवं धारणं यः करोति सदा भयं तस्य न विद्यते रक्ष रक्ष महावीरं हनुमान् मारुतात्मजा सर्वदोषविनाशाय पवनसुत नमोऽस्तु ते रामदूतं दयासिन्धुं जगद्रक्षां करोतु मां वज्रदेहं महाबाहुं हनुमन्तं नमाम्यहं सिंहिकाया विनाशकं
सूर्यास्तम्भनकारकं लङ्काविध्वंसकं वीरं वन्दे वज्रायुधं प्रभुं मन्त्रगुप्तं च एतत्तु रहस्यं भक्तवत्सलं न तस्य शत्रुभयं किञ्चित् न रोगभयं भवेत् तथा दुष्टग्रहादिपीडायां सङ्कटे मारकव्यूहे एतत् कवचं पठित्वा च लभते जयमुत्तमं सर्वरोगप्रशमनं दुःखनाशनकारकं हनुमन्तं विस्मरेन्नित्यं सुखं सौख्यं च लभ्यते इदं स्तोत्रं महापुण्यं पञ्चमुख्यात्मकं शुभं श्रद्धया पठते यस्तु लभते परमं पदम् ॐ नमो हनुमते रुद्रावताराय पञ्चमुखाय दीप्तिमते सर्वरक्षाकराय स्वाहा शत्रुनाशकरक्षाय च नमः पूर्वे मुखे वीर्यवान् कपिमुखः पातु मां सङ्कटे सदा शक्तियुक्तो रक्षणार्थं हनुमान् भक्तवत्सलः दक्षिणे नृसिंहवदनं दहतु पापं समस्तकं दुष्टदैत्यान् विनाशाय भक्तहृदयसम्पदा पश्चिमे गरुडास्यं च विषहरं शुभदायकं भूतप्रेतविनाशाय दुःखशोकविनाशनम् उत्तरमुखे वराहीशं पातालभयभञ्जनं भक्तानां जीवनदं सदा वरप्रदं च नाशकम् ऊर्ध्वे हयग्रीवमुखं ज्ञानबुद्धिप्रदायकं मोहतमस्नाशकं च साधकस्य शुभप्रदं पञ्चवदनसंयुक्तं शान्तिकल्पतरुं विभुं सर्वशत्रुनिवारणं रक्षणं मे प्रदातु तत् दृढं कवचमेतत्तु पञ्चमुखासमुद्भवं धारणं यः करोति सदा भयं तस्य न विद्यते रक्ष रक्ष महावीरं हनुमान् मारुतात्मजा सर्वदोषविनाशाय पवनसुत नमोऽस्तु ते रामदूतं दयासिन्धुं जगद्रक्षां करोतु मां वज्रदेहं महाबाहुं हनुमन्तं नमाम्यहं सिंहिकाया विनाशकं सूर्यास्तम्भनकारकं लङ्काविध्वंसकं वीरं वन्दे वज्रायुधं प्रभुं मन्त्रगुप्तं च एतत्तु रहस्यं भक्तवत्सलं न तस्य शत्रुभयं किञ्चित् न रोगभयं भवेत् तथा दुष्टग्रहादिपीडायां सङ्कटे मारकव्यूहे एतत् कवचं पठित्वा च लभते जयमुत्तमं सर्वरोगप्रशमनं दुःखनाशनकारकं हनुमन्तं विस्मरेन्नित्यं सुखं सौख्यं च लभ्यते इदं स्तोत्रं महापुण्यं पञ्चमुख्यात्मकं शुभं श्रद्धया पठते यस्तु लभते परमं पदम् ॐ नमो हनुमते रुद्रावताराय पञ्चमुखाय दीप्तिमते सर्वरक्षाकराय स्वाहा शत्रुनाशकरक्षाय च नमः पूर्वे मुखे वीर्यवान् कपिमुखः पातु मां सङ्कटे सदा शक्तियुक्तो रक्षणार्थं हनुमान् भक्तवत्सलः दक्षिणे नृसिंहवदनं दहतु पापं समस्तकं दुष्टदैत्यान् विनाशाय भक्तहृदयसम्पदा पश्चिमे गरुडास्यं च विषहरं शुभदायकं
भूतप्रेतविनाशाय दुःखशोकविनाशनम् उत्तरमुखे वराहीशं पातालभयभञ्जनम् भक्तानां जीवनदं सदा वरप्रदं च नाशकम् ऊर्ध्वे हयग्रीवमुखं ज्ञानबुद्धिप्रदायकं मोहतमस्नाशकं च साधकस्य शुभप्रदं पञ्चवदनसंयुक्तं शान्तिकल्पतरुं विभुं सर्वशत्रुनिवारणं रक्षणं मे प्रदातु तत् दृढं कवचमेतत्तु पञ्चमुखासमुद्भवं धारणं यः करोति सदा भयं तस्य न विद्यते रक्ष रक्ष महावीरं हनुमान् मारुतात्मजा सर्वदोषविनाशाय पवनसुत नमोऽस्तु ते रामदूतं दयासिन्धुं जगद्रक्षां करोतु मां वज्रदेहं महाबाहुं हनुमन्तं नमाम्यहं सिंहिकाया विनाशकं सूर्यास्तम्भनकारकं लङ्काविध्वंसकं वीरं वन्दे वज्रायुधं प्रभुं मन्त्रगुप्तं च एतत्तु रहस्यं भक्तवत्सलं न तस्य शत्रुभयं किञ्चित् न रोगभयं भवेत् तथा दुष्टग्रहादिपीडायां सङ्कटे मारकव्यूहे एतत् कवचं पठित्वा च लभते जयमुत्तमं सर्वरोगप्रशमनं दुःखनाशनकारकं हनुमन्तं विस्मरेन्नित्यं सुखं सौख्यं च लभ्यते इदं स्तोत्रं महापुण्यं पञ्चमुख्यात्मकं शुभं श्रद्धया पठते यस्तु लभते परमं पदम् ॐ नमो हनुमते रुद्रावताराय पञ्चमुखाय दीप्तिमते सर्वरक्षाकराय स्वाहा शत्रुनाशकरक्षाय च नमः पूर्वे मुखे वीर्यवान् कपिमुखः पातु मां सङ्कटे सदा शक्तियुक्तो रक्षणार्थं हनुमान् भक्तवत्सलः दक्षिणे नृसिंहवदनं दहतु पापं समस्तकं दुष्टदैत्यान् विनाशाय भक्तहृदयसम्पदा पश्चिमे गरुडास्यं च विषहरं शुभदायकं भूतप्रेतविनाशाय दुःखशोकविनाशनम् उत्तरमुखे वराहीशं पातालभयभञ्जनं भक्तानां जीवनदं सदा वरप्रदं च नाशकम् ऊर्ध्वे हयग्रीवमुखं ज्ञानबुद्धिप्रदायकं मोहतमस्नाशकं च साधकस्य शुभप्रदं पञ्चवदनसंयुक्तं शान्तिकल्पतरुं विभुं सर्वशत्रुनिवारणं रक्षणं मे प्रदातु तत् दृढं कवचमेतत्तु पञ्चमुखासमुद्भवं धारणं यः करोति सदा भयं तस्य न विद्यते रक्ष रक्ष महावीरं हनुमान् मारुतात्मजा सर्वदोषविनाशाय पवनसुत नमोऽस्तु ते रामदूतं दयासिन्धुं जगद्रक्षां करोतु मां वज्रदेहं महाबाहुं हनुमन्तं नमाम्यहं सिंहिकाया विनाशकं सूर्यास्तम्भनकारकं लङ्काविध्वंसकं वीरं वन्दे वज्रायुधं प्रभुं मन्त्रगुप्तं च एतत्तु रहस्यं भक्तवत्सलं न तस्य शत्रुभयं किञ्चित् न रोगभयं भवेत् तथा दुष्टग्रहादिपीडायां
संकटे मारकव्यूहे एतत्कवचं पठित्वा च लभते जयमुत्तमं सर्वरोगप्रशमनं दुःखनाशनकारकं हनुमन्तं विस्मरेन्नित्यं सुखं सौख्यं च लभ्यते। इदं स्तोत्रं महापुण्यं पञ्चमुख्यात्मकं शुभं श्रद्धया पठते यस्तु लभते परमं पदम्। ॐ नमो हनुमते रुद्रावताराय पञ्चमुखाय दीप्तिमते सर्वरक्षाकराय स्वाहा शत्रुनाशकरक्षाय च नमः। पूर्वे मुखे वीर्यवान् कपिमुखः पातु मां संकटे सदा शक्तियुक्तो रक्षणार्थं हनुमान् भक्तवत्सलः। दक्षिणे नृसिंहवदनं दहतु पापं समस्तकं दुष्टदैत्यान् विनाशाय भक्तहृदयसम्पदा। पश्चिमे गरुडास्यं च विषहरं शुभदायकं भूतप्रेतविनाशाय दुःखशोकविनाशनम्। उत्तरमुखे वराहीशं पातालभयभञ्जनं भक्तानां जीवनदं सदा वरप्रदं च नाशकम्। ऊर्ध्वे हयग्रीवमुखं ज्ञानबुद्धिप्रदायकं मोहतमस्नाशकं च साधकस्य शुभप्रदं। पञ्चवदनसंयुक्तं शान्तिकल्पतरुं विभुं सर्वशत्रुनिवारणं रक्षणं मे प्रदातु तत्। दृढं कवचमेतत्तु पञ्चमुखासमुद्भवं धारणं यः करोति सदा भयं तस्य न विद्यते। रक्ष रक्ष महावीरं हनुमान् मारुतात्मजा सर्वदोषविनाशाय पवनसुत नमोऽस्तु ते। रामदूतं दयासिन्धुं जगद्रक्षां करोतु मां वज्रदेहं महाबाहुं हनुमन्तं नमाम्यहं। सिंहिकाया विनाशकं सूर्यास्तम्भनकारकं लङ्काविध्वंसकं वीरं वन्दे वज्रायुधं प्रभुं। मन्त्रगुप्तं च एतत्तु रहस्यं भक्तवत्सलं न तस्य शत्रुभयं किञ्चित् न रोगभयं भवेत् तथा। दुष्टग्रहादिपीडायां संकटे मारकव्यूहे एतत्कवचं पठित्वा च लभते जयमुत्तमं सर्वरोगप्रशमनं दुःखनाशनकारकं हनुमन्तं विस्मरेन्नित्यं सुखं सौख्यं च लभ्यते। इदं स्तोत्रं महापुण्यं पञ्चमुख्यात्मकं शुभं श्रद्धया पठते यस्तु लभते परमं पदम्। श्रीसुदर्शनचक्रे श्रीपञ्चमुखी हनुमान स्तोत्रं श्रीहनुमतार्पणमस्तु। अथ श्रीपञ्चमुखी हनुमान रक्षा स्तोत्रम्। ॐ अञ्जनीसूनवे वद्याय पवनात्मजवेगिने पञ्चवक्त्रमहावीरा रक्ष मां सर्वतः प्रभो। पूर्वकपिमुखं पायात् पापकृद्भयवर्जितं दक्षिणे नृसिंहवक्त्रं च दुष्टदैत्यविनाशकं पश्चिमे गरुडास्यानां विषभयापहं सदा। उत्तरवराहवक्त्रं च दारिद्र्यघ्नं दयानिधिम् ऊर्ध्वे हयग्रीववक्त्रं ज्ञानशक्तिप्रदायकं मध्ये रामभक्तश्रीहनुमान् सर्वकर्मफलप्रदं। हृदि मे मारुतात्माजा
प्राणायुर्बलवर्धनः भुजयोः पातु लोकेशो युद्धे शत्रुनिपातनः नेत्रयोः पातु मे सूर्य समानोज्ज्वलो बलिः कर्णयोः पातु मे शम्भुः नादब्रह्मप्रकाशकः नाकं पातु महावीरः मुखं रक्षतु पावनः जिह्वायां रामनामोक्तः वाणीं सिद्धिप्रदायकः कटे पातु महानाथो गुह्ये पातु वरप्रदः जानुनी मारुतिर्बाहु पादौ पातु हरीश्वरः भूतप्रेतपिशाचादीन् दुष्टग्रहाश्च सर्वथा दूरं नयतु मे वीरः पञ्चवदनपीडनः इदं कवचमत्युग्रं पञ्चमुख्यात्मकं शुभं यः पठे श्रद्धया युक्तो लभते सर्वरक्षणं सिद्धिं ददाति हनुमान् शत्रुशयकरीं परां रक्षां चाभयदां दत्त्वा मोदते कपिकुञ्जरः ॐ अञ्जनीसूनवे वद्याय पवनात्मजवेगिने पञ्चवक्त्रमहावीरा रक्ष मां सर्वतः प्रभो पूर्वकपिमुखं पायात् पापकृद्भयवर्जितं दक्षिणे नृसिंहवक्त्रं च दुष्टदैत्यविनाशकं पश्चिमे गरुडास्यानां विषभयापहं सदा उत्तरवराहवक्त्रं च दारिद्र्यघ्नं दयानिधिम् ऊर्ध्वे हयग्रीववक्त्रं ज्ञानशक्तिप्रदायकं मध्ये रामभक्तश्रीहनुमान् सर्वकर्मफलप्रदं हृदि मे मारुतात्माजा प्राणायुर्बलवर्धनः भुजयोः पातु लोकेशो युद्धे शत्रुनिपातनः नेत्रयोः पातु मे सूर्य समानोज्ज्वलो बलिः कर्णयोः पातु मे शम्भुः नादब्रह्मप्रकाशकः नाकं पातु महावीरः मुखं रक्षतु पावनः जिह्वायां रामनामोक्तः वाणीं सिद्धिप्रदायकः कटे पातु महानाथो गुह्ये पातु वरप्रदः जानुनी मारुतिर्बाहु पादौ पातु हरीश्वरः भूतप्रेतपिशाचादीन् दुष्टग्रहाश्च सर्वथा दूरं नयतु मे वीरः पञ्चवदनपीडनः इदं कवचमत्युग्रं पञ्चमुख्यात्मकं शुभं यः पठे श्रद्धया युक्तो लभते सर्वरक्षणं सिद्धिं ददाति हनुमान् शत्रुशयकरीं परां रक्षां चाभयदां दत्त्वा मोदते कपिकुञ्जरः ॐ अञ्जनीसूनवे वद्याय पवनात्मजवेगिने पञ्चवक्त्रमहावीरा रक्ष मां सर्वतः प्रभो पूर्वकपिमुखं पायात् पापकृद्भयवर्जितं दक्षिणे नृसिंहवक्त्रं च दुष्टदैत्यविनाशकं पश्चिमे गरुडास्यानां विषभयापहं सदा उत्तरवराहवक्त्रं च दारिद्र्यघ्नं दयानिधिम् ऊर्ध्वे हयग्रीववक्त्रं ज्ञानशक्तिप्रदायकं मध्ये रामभक्तश्रीहनुमान् सर्वकर्मफलप्रदं हृदि मे मारुतात्माजा प्राणायुर्बलवर्धनः भुजयोः पातु लोकेशो युद्धे शत्रुनिपातनः नेत्रयोः पातु मे सूर्य
समानोज्ज्वलो बलिः कर्णयोः पातु मे शम्भुः नादब्रह्मप्रकाशकः नाकं पातु महावीरः मुखं रक्षतु पावनः जिह्वायां रामनामोक्तः वाणीं सिद्धिप्रदायकः कटे पातु महानाथो गुह्ये पातु वरप्रदः जानुनी मारुतिर्बाहु पादौ पातु हरीश्वरः भूतप्रेतपिशाचादीन् दुष्टग्रहाश्च सर्वथा दूरं नयतु मे वीरः पञ्चवदनपीडनः इदं कवचमत्युग्रं पञ्चमुख्यात्मकं शुभं यः पठे श्रद्धया युक्तो लभते सर्वरक्षणं सिद्धिं ददाति हनुमान् शत्रुशयकरीं परां रक्षां चाभयदां दत्त्वा मोदते कपिकुञ्जरः ॐ अञ्जनीसूनवे वद्याय पवनात्मजवेगिने पञ्चवक्त्रमहावीरा रक्ष मां सर्वतः प्रभो पूर्वकपिमुखं पायात् पापकृद्भयवर्जितं दक्षिणे नृसिंहवक्त्रं च दुष्टदैत्यविनाशकं पश्चिमे गरुडास्यानां विषभयापहं सदा उत्तरवराहवक्त्रं च दारिद्र्यघ्नं दयानिधिम् ऊर्ध्वे हयग्रीववक्त्रं ज्ञानशक्तिप्रदायकं मध्ये रामभक्तश्रीहनुमान् सर्वकर्मफलप्रदं हृदि मे मारुतात्माजा प्राणायुर्बलवर्धनः भुजयोः पातु लोकेशो युद्धे शत्रुनिपातनः नेत्रयोः पातु मे सूर्य समानोज्ज्वलो बलिः कर्णयोः पातु मे शम्भुः नादब्रह्मप्रकाशकः नाकं पातु महावीरः मुखं रक्षतु पावनः जिह्वायां रामनामोक्तः वाणीं सिद्धिप्रदायकः कटे पातु महानाथो गुह्ये पातु वरप्रदः जानुनी मारुतिर्बाहु पादौ पातु हरीश्वरः भूतप्रेतपिशाचादीन् दुष्टग्रहाश्च सर्वथा दूरं नयतु मे वीरः पञ्चवदनपीडनः इदं कवचमत्युग्रं पञ्चमुख्यात्मकं शुभं यः पठे श्रद्धया युक्तो लभते सर्वरक्षणं सिद्धिं ददाति हनुमान् शत्रुशयकरीं परां रक्षां चाभयदां दत्त्वा मोदते कपिकुञ्जरः ॐ अञ्जनीसूनवे वद्याय पवनात्मजवेगिने पञ्चवक्त्रमहावीरा रक्ष मां सर्वतः प्रभो पूर्वकपिमुखं पायात् पापकृद्भयवर्जितं दक्षिणे नृसिंहवक्त्रं च दुष्टदैत्यविनाशकं पश्चिमे गरुडास्यानां विषभयापहं सदा उत्तरवराहवक्त्रं च दारिद्र्यघ्नं दयानिधिम् ऊर्ध्वे हयग्रीववक्त्रं ज्ञानशक्तिप्रदायकं मध्ये रामभक्तश्रीहनुमान् सर्वकर्मफलप्रदं हृदि मे मारुतात्माजा प्राणायुर्बलवर्धनः भुजयोः पातु लोकेशो युद्धे शत्रुनिपातनः नेत्रयोः पातु मे सूर्य समानोज्ज्वलो बलिः कर्णयोः पातु मे शम्भुः नादब्रह्मप्रकाशकः नाकं पातु महावीरः
मुखं रक्षतु पावनः जिह्वायां रामनामोक्तः वाणीं सिद्धिप्रदायकः कटे पातु महानाथो गुह्ये पातु वरप्रदः जानुनी मारुतिर्बाहु पादौ पातु हरीश्वरः भूतप्रेतपिशाचादीन् दुष्टग्रहाश्च सर्वथा दूरं नयतु मे वीरः पञ्चवदनपीडनः इदं कवचमत्युग्रं पञ्चमुख्यात्मकं शुभं यः पठे श्रद्धया युक्तो लभते सर्वरक्षणं सिद्धिं ददाति हनुमान् शत्रुशयकरीं परां रक्षां चाभयदां दत्त्वा मोदते कपिकुञ्जरः ॐ अञ्जनीसूनवे वद्याय पवनात्मजवेगिने पञ्चवक्त्रमहावीरा रक्ष मां सर्वतः प्रभो पूर्वकपिमुखं पायात् पापकृद्भयवर्जितं दक्षिणे नृसिंहवक्त्रं च दुष्टदैत्यविनाशकं पश्चिमे गरुडास्यानां विषभयापहं सदा उत्तरवराहवक्त्रं च दारिद्र्यघ्नं दयानिधिम् ऊर्ध्वे हयग्रीववक्त्रं ज्ञानशक्तिप्रदायकं मध्ये रामभक्तश्रीहनुमान् सर्वकर्मफलप्रदं हृदि मे मारुतात्माजा प्राणायुर्बलवर्धनः भुजयोः पातु लोकेशो युद्धे शत्रुनिपातनः नेत्रयोः पातु मे सूर्य समानोज्ज्वलो बलिः कर्णयोः पातु मे शम्भुः नादब्रह्मप्रकाशकः नाकं पातु महावीरः मुखं रक्षतु पावनः जिह्वायां रामनामोक्तः वाणीं सिद्धिप्रदायकः कटे पातु महानाथो गुह्ये पातु वरप्रदः जानुनी मारुतिर्बाहु पादौ पातु हरीश्वरः भूतप्रेतपिशाचादीन् दुष्टग्रहाश्च सर्वथा दूरं नयतु मे वीरः पञ्चवदनपीडनः इदं कवचमत्युग्रं पञ्चमुख्यात्मकं शुभं यः पठे श्रद्धया युक्तो लभते सर्वरक्षणं सिद्धिं ददाति हनुमान् शत्रुशयकरीं परां रक्षां चाभयदां दत्त्वा मोदते कपिकुञ्जरः ॐ अञ्जनीसूनवे वद्याय पवनात्मजवेगिने पञ्चवक्त्रमहावीरा रक्ष मां सर्वतः प्रभो पूर्वकपिमुखं पायात् पापकृद्भयवर्जितं दक्षिणे नृसिंहवक्त्रं च दुष्टदैत्यविनाशकं पश्चिमे गरुडास्यानां विषभयापहं सदा उत्तरवराहवक्त्रं च दारिद्र्यघ्नं दयानिधिम् ऊर्ध्वे हयग्रीववक्त्रं ज्ञानशक्तिप्रदायकं मध्ये रामभक्तश्रीहनुमान् सर्वकर्मफलप्रदं हृदि मे मारुतात्माजा प्राणायुर्बलवर्धनः भुजयोः पातु लोकेशो युद्धे शत्रुनिपातनः नेत्रयोः पातु मे सूर्य समानोज्ज्वलो बलिः कर्णयोः पातु मे शम्भुः नादब्रह्मप्रकाशकः नाकं पातु महावीरः मुखं रक्षतु पावनः जिह्वायां रामनामोक्तः वाणीं सिद्धिप्रदायकः कटे पातु महानाथो
गुह्ये पातु वरप्रदः जानुनी मारुतिर्बाहु पादौ पातु हरीश्वरः भूतप्रेतपिशाचादीन् दुष्टग्रहाश्च सर्वथा दूरं नयतु मे वीरः पञ्चवदनपीडनः इदं कवचमत्युग्रं पञ्चमुख्यात्मकं शुभं यः पठे श्रद्धया युक्तो लभते सर्वरक्षणं सिद्धिं ददाति हनुमान् शत्रुशयकरीं परां रक्षां चाभयदां दत्त्वा मोदते कपिकुञ्जरः ॐ अञ्जनीसूनवे वद्याय पवनात्मजवेगिने पञ्चवक्त्रमहावीरा रक्ष मां सर्वतः प्रभो पूर्वकपिमुखं पायात् पापकृद्भयवर्जितं दक्षिणे नृसिंहवक्त्रं च दुष्टदैत्यविनाशकं पश्चिमे गरुडास्यानां विषभयापहं सदा उत्तरवराहवक्त्रं च दारिद्र्यघ्नं दयानिधिम् ऊर्ध्वे हयग्रीववक्त्रं ज्ञानशक्तिप्रदायकं मध्ये रामभक्तश्रीहनुमान् सर्वकर्मफलप्रदं हृदि मे मारुतात्माजा प्राणायुर्बलवर्धनः भुजयोः पातु लोकेशो युद्धे शत्रुनिपातनः नेत्रयोः पातु मे सूर्य समानोज्ज्वलो बलिः कर्णयोः पातु मे शम्भुः नादब्रह्मप्रकाशकः नाकं पातु महावीरः मुखं रक्षतु पावनः जिह्वायां रामनामोक्तः वाणीं सिद्धिप्रदायकः कटे पातु महानाथो गुह्ये पातु वरप्रदः जानुनी मारुतिर्बाहु पादौ पातु हरीश्वरः भूतप्रेतपिशाचादीन् दुष्टग्रहाश्च सर्वथा दूरं नयतु मे वीरः पञ्चवदनपीडनः इदं कवचमत्युग्रं पञ्चमुख्यात्मकं शुभं यः पठे श्रद्धया युक्तो लभते सर्वरक्षणं सिद्धिं ददाति हनुमान् शत्रुशयकरीं परां रक्षां चाभयदां दत्त्वा मोदते कपिकुञ्जरः ॐ अञ्जनीसूनवे वद्याय पवनात्मजवेगिने पञ्चवक्त्रमहावीरा रक्ष मां सर्वतः प्रभो पूर्वकपिमुखं पायात् पापकृद्भयवर्जितं दक्षिणे नृसिंहवक्त्रं च दुष्टदैत्यविनाशकं पश्चिमे गरुडास्यानां विषभयापहं सदा उत्तरवराहवक्त्रं च दारिद्र्यघ्नं दयानिधिम् ऊर्ध्वे हयग्रीववक्त्रं ज्ञानशक्तिप्रदायकं मध्ये रामभक्तश्रीहनुमान् सर्वकर्मफलप्रदं हृदि मे मारुतात्माजा प्राणायुर्बलवर्धनः भुजयोः पातु लोकेशो युद्धे शत्रुनिपातनः नेत्रयोः पातु मे सूर्य समानोज्ज्वलो बलिः कर्णयोः पातु मे शम्भुः नादब्रह्मप्रकाशकः नाकं पातु महावीरः मुखं रक्षतु पावनः जिह्वायां रामनामोक्तः वाणीं सिद्धिप्रदायकः कटे पातु महानाथो गुह्ये पातु वरप्रदः जानुनी मारुतिर्बाहु पादौ पातु हरीश्वरः भूतप्रेतपिशाचादीन्
दुष्टग्रहाश्च सर्वथा दूरं नयतु मे वीरः पञ्चवदनपीडनः इदं कवचमत्युग्रं पञ्चमुख्यात्मकं शुभं यः पठे श्रद्धया युक्तो लभते सर्वरक्षणं सिद्धिं ददाति हनुमान् शत्रुशयकरीं परां रक्षां चाभयदां दत्त्वा मोदते कपिकुञ्जरः ॐ अञ्जनीसूनवे वद्याय पवनात्मजवेगिने पञ्चवक्त्रमहावीरा रक्ष मां सर्वतः प्रभो पूर्वकपिमुखं पायात् पापकृद्भयवर्जितं दक्षिणे नृसिंहवक्त्रं च दुष्टदैत्यविनाशकं पश्चिमे गरुडास्यानां विषभयापहं सदा उत्तरवराहवक्त्रं च दारिद्र्यघ्नं दयानिधिम् ऊर्ध्वे हयग्रीववक्त्रं ज्ञानशक्तिप्रदायकं मध्ये रामभक्तश्रीहनुमान् सर्वकर्मफलप्रदं हृदि मे मारुतात्माजा प्राणायुर्बलवर्धनः भुजयोः पातु लोकेशो युद्धे शत्रुनिपातनः नेत्रयोः पातु मे सूर्य समानोज्ज्वलो बलिः कर्णयोः पातु मे शम्भुः नादब्रह्मप्रकाशकः नाकं पातु महावीरः मुखं रक्षतु पावनः जिह्वायां रामनामोक्तः वाणीं सिद्धिप्रदायकः कटे पातु महानाथो गुह्ये पातु वरप्रदः जानुनी मारुतिर्बाहु पादौ पातु हरीश्वरः भूतप्रेतपिशाचादीन् दुष्टग्रहाश्च सर्वथा दूरं नयतु मे वीरः पञ्चवदनपीडनः इदं कवचमत्युग्रं पञ्चमुख्यात्मकं शुभं यः पठे श्रद्धया युक्तो लभते सर्वरक्षणं सिद्धिं ददाति हनुमान् शत्रुशयकरीं परां रक्षां चाभयदां दत्त्वा मोदते कपिकुञ्जरः ॐ अञ्जनीसूनवे वद्याय पवनात्मजवेगिने पञ्चवक्त्रमहावीरा रक्ष मां सर्वतः प्रभो पूर्वकपिमुखं पायात् पापकृद्भयवर्जितं दक्षिणे नृसिंहवक्त्रं च दुष्टदैत्यविनाशकं पश्चिमे गरुडास्यानां विषभयापहं सदा उत्तरवराहवक्त्रं च दारिद्र्यघ्नं दयानिधिम् ऊर्ध्वे हयग्रीववक्त्रं ज्ञानशक्तिप्रदायकं मध्ये रामभक्तश्रीहनुमान् सर्वकर्मफलप्रदं हृदि मे मारुतात्माजा प्राणायुर्बलवर्धनः भुजयोः पातु लोकेशो युद्धे शत्रुनिपातनः नेत्रयोः पातु मे सूर्य समानोज्ज्वलो बलिः कर्णयोः पातु मे शम्भुः नादब्रह्मप्रकाशकः नाकं पातु महावीरः मुखं रक्षतु पावनः जिह्वायां रामनामोक्तः वाणीं सिद्धिप्रदायकः कटे पातु महानाथो गुह्ये पातु वरप्रदः जानुनी मारुतिर्बाहु पादौ पातु हरीश्वरः भूतप्रेतपिशाचादीन् दुष्टग्रहाश्च सर्वथा दूरं नयतु मे वीरः पञ्चवदनपीडनः इदं कवचमत्युग्रं
पञ्चमुख्यात्मकं शुभं यः पठे श्रद्धया युक्तो लभते सर्वरक्षणं सिद्धिं ददाति हनुमान् शत्रुक्षयकरीं परां रक्षां चाभयदां दत्त्वा मोदते कपिकुञ्जरः। श्रीसुदर्शनचक्रे पञ्चमुखी हनुमान् रक्षा स्तोत्रम् श्रीहनुमतार्पणमस्तु।